संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में आपने चतुर्थी विभक्ति रूपों के बारे में और उनके प्रयोग के बारे में सारी जानकारी प्राप्त की है। इस पाठ में आगे चलकर पंचमी विभक्ति के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं चतुर्थी विभक्ति प्रयोगः कुत्र कुत्र भवति इति ज्ञातवन्तः। इदानीं तस्य पुनः स्मरणं कुर्मः। यथा जननी भिक्षुकाय रोटिकां ददाति, बालकाय दुग्धं रोचते, दुर्योधनः अर्जुनाय द्रुह्यति, सरस्वत्यै नमः। इदानीं भवन्तः एकम् एकम् उदाहरणं वदन्तु। भवान् वदतु। मम गुरवे कोलाहलः न रोचते। वासुदेवः भगिन्यै प्रियवस्तु ददाति, मह्यं मधुरं रोचते। शैवाः शिवाय नमः इति वदन्ति। सर्वेभ्यः स्वस्ति। विष्णवे नमः। देवाः भक्तेभ्यः वरं यच्छन्ति। भीमः बकासुराय क्रुध्यति। रामः लक्ष्मणाय न कुप्यति। देवदत्ताय विद्या रोचते। उत्तमम्। छात्रेभ्यः पाठः रोचते। शबरी रामाय फलं दत्तवती। मित्रेभ्यः फलं रोचते। भगिनी सखेभ्यः फलं ददाति। रमेशः देवाय पुष्पाणि समर्पयति। नारायणाय नलिनाय तलोचनाय, नारायणाय नलिनाय तलोचनाय, नामावशेषित महाबलिवैभवाय, नामावशेषित महाबलि वैभवाय, नानाचराचर नानाचराचर विधायक जन्मदेश, नाभिपुटाय नाभिपुटाय पुरुषाय नमः परस्मै, नमः परस्मै, नमः परस्मै। इदानीम् एकं नूतनम् अंशं जानीमः। हस्तः सुधाखण्डः। सुधाखण्डः हस्तात् पतति। चषकः जलम्। जलं चषकात् पतति। हस्तः हस्तः हस्तात्। चषकः चषकात्। वृक्षः वृक्षात्। वृक्षात् फलं पतति। हस्तात् सुधाखण्डः पतति। चषकात् जलं पतति। वृक्षात् फलं पतति। वृक्षात्
फलं पतति वृक्षात् फलं पतति पुस्तकात् पत्रं पतति पुस्तकात् पत्रं पतति हस्तः हस्तात् वृक्षः वृक्षात् विद्यालयः विद्यालयात् ग्रामः नगरं मंदिरं हस्तः हस्तात् हस्तः हस्तात् वृक्षः वृक्षात् पुस्तकं पुस्तकात् एतानि पंचमी विभक्ति रूपाणि एकवारं वयम् एतस्य अभ्यासं कुर्मः हस्तः हस्तात् वृक्षः पुस्तकं वित्तकोशः ग्रन्थालयः देवालयः पुस्तकालयः गृहम् उद्यानम् आपणः नगरम् अश्वः। अब आप जान चुके हैं कि अकारंत पुल्लिंग और नपुंसकलिंग शब्दों के पंचमी विभक्ति एक वचन रूप आपणात्, ग्रामात्, नगरात्, मंदिरात् इस प्रकार होते हैं। इदानीम् एकम् अभ्यासं कुर्मः। अहं वदामि फलं वृक्षः पतति। भवन्तः वदन्तु फलं वृक्षात् पतति। फलं वृक्षः पतति। लेखनी आसन्दः पतति। बालः अश्वः पतति। पिता कार्यालयः आगच्छति। माता मन्दिरम् आगच्छति। छात्रः विद्यालयः आगच्छति। सः आपणः धनम् आनयति। एषः नगरं फलम् आनयति। इदानीं भवन्तः अकारान्त पुल्लिंग नपुंसकलिंग शब्दानां पंचमी विभक्तेः रूपाणि ज्ञातवन्तः। तस्य उपयोगं कृत्वा भवन्तः एकमेकं वाक्यं वदन्तु। भवान् वदतु। बालिका लोकयानात् अवतरति। उत्तमम्। पुत्रः वनात् काष्ठानि आनयति। गृहस्थः गृहात् निर्गच्छति। कृषिकः क्षेत्रात् गृहम् आगच्छति। भिक्षुकः नगरात् नगरं भ्रमति। अहं ग्रन्थालयात् ग्रन्थं नयामि। अहं श्रीनिवासनगरात् अक्षरं प्रति गच्छामि। भवान् वदतु। पिता नगरात् आगच्छति। आकाशात् धूमकेतुः पतति। अहं विद्यालयात् गृहं गच्छामि। विष्णुः अम्बरात् अवतरति। शिशुः सोपानात् पतति।
भास्करः आपणात् गृहं गच्छति। उत्तमम्। भ्राता कूपात् जलम् आनयति। बालः भवनात् पतति। स्थालिका माला, माला स्थालिकायाः पतति। पेटिका, अहं पेटिकायाः उपनेत्रं स्वीकरोमि। पेटिकायाः उपनेत्रं स्वीकरोमि। लेखनी, लेखन्याः पुनःपूर्णी पतति। लेखन्याः पुनःपूर्णी पतति। स्थालिका स्थालिकायाः। पेटिका, पेटिकायाः। स्थालिका स्थालिकायाः। पेटिका पेटिकायाः। लेखनी लेखन्याः। स्थालिका स्थालिकायाः। पेटिका पेटिकायाः। लेखनी लेखन्याः। एतानि आकारान्त इकारान्त स्त्रीलिंग शब्दानां पंचमी विभक्ति रूपाणि। वयम् एतस्य अभ्यासं कुर्मः। स्थालिका स्थालिकायाः। माला वाटिका द्वारिका मथुरा शाला कूपी नदी लेखनी अंकनी भगिनी देवी जननी। आकारांत और ईकारांत स्त्रीलिंग शब्दों के पंचमी विभक्ति एकवचन के रूप शालायाः मालायाः लेखन्याः इस प्रकार होते हैं। इदानीम् एतादृशानि वाक्यानि वयं वदामः। यथा पुष्पं मालायाः पतति। शीला शालायाः गृहम् आगच्छति। भवन्तः वदन्तु। भवान् वदतु। अहं सहोदर्याः पुष्पाणि स्वीकरोमि। अध्यापिका शालायाः आगतवती। अहं देव्याः वरं स्वीकरोमि। मित्रम् अयोध्यायाः आगच्छति। नाविकः नौकायाः पतति। मम माता गंगायाः जलम् आनयति। बाला बालिकायाः पुस्तकं स्वीकरोति। अहं द्वारकायाः गोपीचन्दनम् आनयामि। सीता पाठशालायाः गृहं गच्छति। अहं मथुरायाः प्रसादम् आनयामि। उत्तमम्। इदानीं वयं बहुवचनरूपाणाम् अभ्यासं कुर्मः। पूर्वं रूपाणि जानीमः। वृक्षात् वृक्षाभ्यां वृक्षेभ्यः विद्यालयात् विद्यालयेभ्यः नगरात्
मंदिरात् पेटिकायाः शाटिकायाः वाटिकायाः लेखन्याः नद्याः अहम् एकवचने वाक्यानि वदामि, भवन्तः बहुवचने परिवर्तयन्तु। यात्रिकः विदेशात् आगच्छति। छात्रः विद्यालयात् आगच्छति। वृद्धः वाटिकायाः आगच्छति। महिला शालायाः आगच्छति। पंचमी बहुवचन में ग्रामेभ्यः, नगरेभ्यः, मालाभ्यः, लेखनीभ्यः ऐसे रूप होंगे। वयम् इदानीम् एकं सुभाषितं शृणुमः। येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति मनुष्यरूपेण मृगाश्चरन्ति। येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति ते मर्त्यलोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति मनुष्यरूपेण मृगाश्चरन्ति। सुभाषितस्य अर्थः अस्ति मानवेन केचन गुणाः अवश्यं सम्पादनीयाः, यथा विद्या, दानशीलता, तपः, शीलम् इत्यादयः। गुणानां कारणतः एव मनुष्यः श्रेष्ठः इति उच्यते खलु। गुणरहिताः मानवाः पशुतुल्याः भवन्ति। मनुष्यरूपेण मृगाश्चरन्ति इति सुभाषितकारः वदति। अर्थात् तादृशाः जनाः मनुष्यरूपं धरन्तः अपि
मृगाः एव। सुभाषित का अर्थ: प्रत्येक मनुष्य को इस संसार में कुछ अत्यावश्यक गुणों को प्राप्त करना ही चाहिए। जिस मनुष्य के पास न तो विद्या है, न दान करने की इच्छा है, न उत्तम चरित्र ही है, न तो उसके पास उत्तम गुण ही है और न ही वह धर्म का पालन करता है, इस प्रकार का मनुष्य होकर भी इस संसार में पशु के समान इस पवित्र धरती पर भार स्वरूप है। अहम् इदानीम् एकां कथां वदामि। एकः कृषकः आसीत्। तस्य नाम गणपतिः। सः परिश्रमशीलः आसीत्। सः श्रद्धया कृषिकार्यं करोति। तस्य पत्नी अपि तस्य साहाय्यं करोति। गणपतेः गृहे धेनवः, वृषभाः, पालिताः मार्जारः, कुक्कुराः च आसन्। गृहस्य समीपे आम्रवृक्षाः अपि आसन्। आम्रवृक्षाः गणपतेः पिता आरोपितवान् आसीत्। गणपतेः एकः पुत्रः आसीत्। तस्य नाम जयन्तः। जयन्तः कृषिविज्ञान विद्याविभूषितः छात्रवृत्तिं सम्पाद्य अमेरिका देशं प्रति गच्छति। तत्र विद्याभ्यासं कृत्वा पुनः स्वदेशं प्रति आगच्छति। सः मुम्बै नगरे प्रशासनिक अधिकारी भवति। जयन्तः एकदा ग्रामस्थं स्वगृहं प्रति आगच्छति। तत्र कतिचित् दिनानि तिष्ठति। सः एकं गोवत्सं पश्यति। तस्य गोवत्सस्य आयुः 6 मासः अस्ति। जयन्तः गोवत्सं तुष्टं कर्तुं प्रयत्नं कृतवान्। सः प्रतिदिनं गोवत्सस्य 2-3 स्नानं कारयति। स्वच्छे वातानुकूलिते प्रकोष्ठे तं गोवत्सं स्थापयति। प्रतिदिनं नूतनानि जैविकानि औषधानि सूचीद्वारा तस्य शरीरं प्रवेशयति। एवं बहु प्रयत्नं करोति। 6 मासाः अतीताः। गोवत्सः पुष्टः अभवत्। तस्य शरीरं मांसलम् अभवत्। किन्तु तस्य शृङ्गे न उदिते। जयन्तः चिन्तितवान्, एतस्य कृते नूतनानि औषधानि दातव्यानि। अनन्तरं सः पुनः अपि औषधानि दत्तवान्। तथापि तस्य शृङ्गे न उदिते। शृङ्गोदयस्य चिह्नमपि न दृश्यते। तस्य भागः मृदुः एव दृश्यते। जयन्तः विफलः जातः। गणपतिः स्वपुत्रस्य प्रयोगान् पश्यति, किन्तु सः किमपि न वदति। एकदा जयन्तः 2-3 मासान् यावत् अन्यत्र गतवान्। गोवत्सस्य कार्यं पित्रे दत्तवान्। गणपतिः गोवत्सं बन्धमुक्तं कृतवान्। स्वक्षेत्रं प्रति नीतवान्। आरम्भे स्वशरीरभारकारणतः सः गोवत्सः शनैः चलति। अनन्तरं सः तत्र अन्यैः गोवत्सैः सह क्रीडति। मृत्तिकया क्रीडति। मृत्तिकां शिरसि स्थापयति, पतति, अन्यैः सह संघर्षं करोति। एवं कृत्वा कृत्वा सः दृढः भवति। एकदा गणपतिः सहजतया गोवत्सस्य शिरः स्पृशति। तत्र किञ्चित् काठिन्यं दृश्यते। सः पुनः अपि निरीक्षणं करोति। तत्र शृङ्गाङ्कुरस्य चिह्नं पश्यति। अनन्तरं जयन्तः आगच्छति। जयन्तः गोवत्सस्य शिरसि शृङ्गे दृष्टवान्। सः पितरं पृष्टवान्, मया दत्तानि औषधानि भवान्
प्रतिदिनं दत्तवान् खलु, तस्य एव एषः प्रभावः। गणपतिः उक्तवान्, नैव, अहम् औषधं सर्वथा न दत्तवान् एव, एतत्तु नैसर्गिकम् एव। अहं तं क्षेत्रं प्रति नीतवान्। तत्र मृत्तिकामर्दनेन समवयस्कैः सह संघर्षेण मुक्तवातावरणे तस्य शरीरं मनः च विकसितम्। एषः चमत्कारः मया न कृतः, एषः निसर्गेण एव कृतः चमत्कारः। जयन्तः अपि पितुः वाक्यानि मौनेन अङ्गीकृतवान्। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद। Thank you.